अथैकषष्टितमः सर्गः। ततो रामो महातेजा धनुरादाय वीर्यवान् किरीटिनम् महाकायम् कुम्भकर्णम् ददर्शः। तम् दृष्ट्वा राक्षसश्रेष्ठम् पर्वताकारदर्शनम् क्रममाणमिवाकाशम् पुरा नारायणम् यथा सतोयाम्बुदसङ्काशम् काञ्चनाङ्गदभूषणम् दृष्ट्वा पुनः प्रदुद्राव वानराणाम् महाचमूः विद्रुताम् वाहिनीम् दृष्ट्वा वर्धमानम् च राक्षसम् स विस्मितमिदम् रामो विभीषणमुवाचः कोऽसौ पर्वतसङ्काशः किरीटी हरिलोचनः लङ्कायाम् दृश्यते वीरः स विद्युदिवतो यदः पृथिव्याम् केतुभूतोऽसौ महानेकोऽत्र दृश्यते यम् दृष्ट्वा वानराः सर्वे विद्रवन्ति ततस्ततः आचक्ष्वसु महान् कोऽसौ रक्षो वा यदि वासुरः न मयैवम् विधम् भूतम् दृष्टपूर्वम् कदाचन सम्पृष्टो राजपुत्रेण रामेणाक्लिष्टकर्मणा विभीषणो महाप्राज्ञः काकुत्स्थमिदमब्रवीत् येन वैवस्वतो युद्धे वासवश्च पराजितः सैष विश्रवसः पुत्रः कुम्भकर्णः प्रतापवान् अस्य प्रमाणसदृशो राक्षसोऽन्यो न विद्यते एतेन देवायुधिदानवाश्च यक्षा भुजङ्गाः पिशिताशनाश्च गन्धर्वविद्याधरकिन्नराश्च सहस्रशो राघव सम्प्रभग्नाः शूलपाणिम् विरूपाक्षम् कुम्भकर्णम् महाबलम् हन्तुम् न शेकुस्त्रिदशाः कालोऽयमिति मोहिताः प्रकृत्या ह्येष तेजस्वी कुम्भकर्णो महाबलः अन्येषाम् राक्षसेन्द्राणाम् वरदानकृतम् बलम् बालेन जातमात्रेण क्षुधार्तेन महात्मना भक्षितानि सहस्राणि प्रजानाम् सुबहून्यपि तेषु सम्भक्ष्यमाणेषु प्रजाभयनिपीडिताः यान्ति स्म शरणम् शक्रम् तमर्प्यर्थम् न्यवेदयन् स कुम्भकर्णम् कुपितो महेन्द्रो जघानवज्रेण शितेन वज्री स शक्रवज्राभिहतो महात्मा च चालकोपाच्च भृशम् ननाद तस्य नानद्यमानस्य कुम्भकर्णस्य रक्षसः श्रुत्वा निनादम् वित्रस्ताः प्रजा भूयो वितत्रसुः ततः क्रुद्धो महेन्द्रस्य कुम्भकर्णो महाबलः निष्कृष्यैरावताद्दन्तम् जघानोरसि वासवम् कुम्भकर्णप्रहारार्तो विजज्वालसवासवः ततो विषेदुः सहसा देवा ब्रह्मर्षिदानवाः प्रजाभिः सह शक्रश्च ययौ स्थानम् स्वयम्भुवः कुम्भकर्णस्य दौरात्म्यम् शशंसुस्ते प्रजापतेः प्रजानाम् भक्षणम् चापि देवानाम् चापि धर्षणम् आश्रमध्वंसनम् चापि परस्त्रीहरणम् भृशम् एवम् प्रजा यदि त्वेष भक्षयिष्यति नित्यशः अचिरेणैव कालेन शून्यो लोको भविष्यति वासवस्य वचः श्रुत्वा सर्वलोकपितामहः रक्षांस्यावाहयामास कुम्भकर्णम् ददर्शः कुम्भकर्णम् समीक्ष्यैव वितत्रास प्रजापतिः कुम्भकर्णमथाश्वस्तः स्वयम्भूरिदमब्रवीत् ध्रुवम् लोकविनाशाय पौलस्त्येनासि निर्मितः तस्मात् त्वमद्य प्रभृतिमृतकल्पः शयिष्यसे ब्रह्मशापाभिभूतोऽथ निपपाताग्रतः प्रभोः ततः परमसम्भ्रान्तो रावणो वाक्यमब्रवीत् प्रवद्धः काञ्चनो वृक्षः फलकाले निकृत्यते न नप्तारम् स्वकम् न्याय्यम् शप्तुमेवम् प्रजापते न मिथ्यावचनश्च त्वम् स्वप्स्यत्येव न संशयः कालस्तु क्रियतामस्य शयने जागरे तथा रावणस्य वचः श्रुत्वा स्वयम्भूरिदमब्रवीत् शयिता ह्येष षण्मासमेकाहम् जागरिष्यति एकेनाह्नात्वसौ वीरश्चरन् भूमिम् बुभुक्षितः व्यात्तास्यो भक्षयेल्लोकान् संवृद्ध इव पावकः
सोऽसौ व्यसनमापन्नः कुम्भकर्णमबोधयत् त्वत्पराक्रमभीतश्च राजा सम्प्रति रावणः स एष निर्गतो वीरः शिबिरात् भीमविक्रमः वानरान् भृशसङ्क्रुद्धो भक्षयन् परिधावति कुम्भकर्णम् समीक्ष्यैव हरयोऽद्य प्रदुद्रुवुः कथमेनम् रणे क्रुद्धम् वारयिष्यन्ति वानराः उच्यन्ताम् वानराः सर्वे यन्त्रमेतत्समुच्छ्रितम् इति विज्ञाय हरयो भविष्यन्तीह निर्भयाः विभीषणवचः श्रुत्वा हेतुमत्सु मुखोद्गतम् उवाच राघवो वाक्यम् नीलम् सेनापतिम् तदा गच्छ सैन्यानि सर्वाणि व्यूह्य तिष्ठस्व पावके द्वाराण्यादाय लङ्कायाश्चर्याश्चास्याथ सङ्क्रमान् शैलशृङ्गाणि वृक्षांश्च शिलाश्चाप्युपसंहरन् भवन्तः सायुधाः सर्वे वानराः शैलपाणयः राघवेण समादिष्टो नीलो हरिचमूपतिः शशास वानराणीकम् यथावत्कपिकुञ्जरः ततो गवाक्षः शरभो हनूमानङ्गदस्तथा शैलशृङ्गाणि शैलाभा गृहीत्वा द्वारमभ्ययुः रामवाक्यमुपश्रुत्य हरयोजितकाशिनः पादपैरर्दयन् वीरा वानराः परवाहिनीम् ततो हरीणाम् तदनीकमुग्रम् रराजशैलोद्यतवृक्षहस्तम् गिरेः समीपानुगतम् यथैव महन्महाम्भोधरजालमुग्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 61तमः सर्गः।